ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशा चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं हंसरैमे शिरः पातो कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसराश्चललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतो दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयं दा धनदा कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्रे जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशा चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं हंसरैमे शिरः पातो कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसराश्चललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतो दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयं दा धनदा कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्रे जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशा चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं हंसरैमे शिरः पातो कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसराश्चललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतो दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयं दा धनदा कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्रे जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशा चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं हंसरैमे शिरः पातो कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसराश्चललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतो दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयं दा धनदा कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्रे जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं हंसरैमे शिरः पातो कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरश्चललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयं दा धनदा कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्रे जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं हंसरैमे शिरः पातो कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरश्चललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयं दा धनदा कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्रे जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं हंसरैमे शिरः पातो कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसराश्चललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयं दा धनदा कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशा चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं हंसरैमे शिरः पातो कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसराश्चललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयं दा धनदा कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशा चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं हंसरैमे शिरः पातो कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसराश्चललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं। जयं दा धनदा कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्रे जगदाधाररूपणीं। चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं। परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशा चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं। हंसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसलकरीं नेत्रे च हसराश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं। जयं दा धनदा कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्रे जगदाधाररूपणीं। चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं। परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढाम् अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशा चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारु चिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीकटिनिम्ननाभिनितम्बनीं। हंसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसलकरीं नेत्रे च हसराश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं। जयं दा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्रे जगदाधाररूपिणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ॐ देवी कूष्माण्डायै नमः।